ओम नमो भगवते वासुदेवाय नमः। प्रिय भक्तों, विष्णु सहस्त्र नाम भगवान श्री हरि विष्णु अर्थात भगवान नारायण के 1000 नामों की वह श्रृंखला है जिसे जपने मात्र से मानव के समस्त दुख और कष्ट दूर हो जाते हैं और भगवान विष्णु की अगाध कृपा प्राप्त होती है। श्री हरि भगवान विष्णु के 1000 नामों के स्मरण मात्र से मनुष्य के पातकों का नाश हो जाता है। जो भी मनुष्य भगवान विष्णु के 1000 नामों को जपता है उसकी आयु, विद्या, यश, बल बढ़ने के साथ साथ वह संपन्नता, सफलता, आरोग्य और सौभाग्य प्राप्त करता है। उसकी समस्त मनोकामनाएं पूर्ण होती है और वह दैवीय सुख, ऐश्वर्य, संपदा के साथ साथ संपन्नता का स्वामी बनता है। ओम नमो भगवते वासुदेवाय नमः। ओम विश्वम विष्णु वसिष्ठकारो भूत भव्य भवत प्रभु भूत कृत भूत भृत भावो भूतात्मा भूत भावनः पूतात्मा परमात्मा च मुक्तानां परम गतिः अव्यः पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान केशवः पुरुषोत्तमः शर्वः सर्वः शिवः स्थाणुः भूतादिः निधिः अव्ययः संभवो भावनो भर्ता प्रभवः प्रभुः ईश्वरः स्वयंभू शंभु आदित्यः पुष्कराक्षो महाश्वनः अनादि निधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभु विश्वकर्मा मनु स्वस्था स्थविष्ठः स्थवीरो ध्रुवः अग्राः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतः त्रिककुब धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिः आत्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्यह सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिः अच्युतः वृषाकपिः अमेयात्मा सर्वयोग विनिश्रतः वसुमनः सत्यः समात्मा संमितः समः अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहु क्षीरावभ्रु विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक सेनो जनार्दनः वेदो वेदविद अव्यंगो वेदांगो वेद कवि लोकाक्षः सुराक्षयो धर्माक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दृष्टः चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिः ऊर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरहा माधवो मधु अति इंद्रियो महामायो महोत्साहो महाबलः महाबुद्धिः महावीर्यो महाशक्तिः महाधृतिः अनिर्देश्य वपुः श्रीमान अमेयात्मा महाद्रिधृक् महेशवासो महीभर्ता श्रीनिवासः सत्तां गतिः अनिरुद्धः सुरानंदो गोविंदो गोविंदां पतिः मरीचिः दमनो हंसः सुपर्णो भुज गोत्तमः हिरण्यनाभः सूतपाः पद्मनाभः प्रजापति अमृत्यु सर्वदृक्सिंह सन्दाता संधिमान स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुः गुरुत्तमो धामः सत्यः सत्य पराक्रमः निमिषो अनिमिषः स्त्रवी
वाजपतिः उदार धी अग्रणी ग्रामणी श्रीमान न्यायो नेता समीरणः सहस्त्र मूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवृत्तात्मा संवृत्तः सम प्रमर्दनः अह संवर्तको वही अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभु सत्कर्मा सत्कृतः साधु जहिनुः नारायणो नरः असंख्येयो अप्रयात्मा विशिष्टः शिष्ट कृतसूचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुति सागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजः तेजो धृतिधरः प्रकाश आत्मा प्रतापनः रिद्धः स्पष्टोक्षरो मंत्रः चंद्राक्षुः भास्कर धृतिः अमृतान शुद्ध भवो भानु ससबिंदु सुरेश्वरः औषधम जगतः सेतु सत्यधर्म पराक्रमः भूत भव्य भवतनाथः पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभु युगादि कृत युगावर्तो नैकमायो महाशनः अदृश्य व्यक्त रूपश्च सहस्रजित अनंतजित इष्टो विशिष्टः शिष्टेष्टः श्रीखंडी नशुहो वृषः क्रोधहा क्रोधकृत कर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वाश वानुजः अपाम निधिर शिष्टानम अप्रमत्तः प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वरदो वायु वाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरंदरः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविंदाक्षः पद्मगर्भः शरीरभृत् महर्धि रिद्धो मृधात्मा महाक्षो गरुड़ ध्वजः अतुलः सर्भो भीमः समज्ञो हवीर हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान समित्तंजयः विक्षरो रोहितो मार्गो हेतु दामोदरः शः महीधरो महाभागो वेगमान अमिताक्षणः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनो गुः व्यवसायो व्यवस्थानः संस्थानः स्थनदो ध्रुवः परर रद्वी परम स्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो वीरजो मार्गो नेयो नयो अनयः वीरः शक्तिमन्तां श्रेष्ठः धर्मो धर्म विद्युत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुधनो व्यापतो वायुर् धोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णः स्थविष्टो अभूर्धर्म यूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रम सत्तां गतिः सर्वदर्शी विमुक्तानां सर्वज्ञो ज्ञानमुक्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीर बाहुर्विदारणः स्वावप्नः स्ववशो व्यापी नैकात्मा नैक कर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप् धर्मकृत धर्मी सद सत्क्षरम अक्षरम अविज्ञाता सहस्त्रांशो विधाता कृतलक्षणम गर्भस्थि नेमि सत्वथः
सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत् गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूत भृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरीजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भोनि निधि रन्तात्मा महो दधिशयो अंतकः अजो महार्हः श्वः भाव्यो जितामित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपति त्रिपद स्त्री दशाक्षयो महाशृंगः कृतान्तकृत महावराहो गोविंदः सुशेषः कनकांदगी गुहो गंभीरो गहनो गुप्तचक्र गदाधरः वेदाः श्वांगो अजितः कृष्णो द्रोणः संकर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगानंदी वनमाली हलायुद्धः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुगंध्वा खंडपर सुरदारुणो द्रवीणप्रदः दिवि स्पक सर्वद्रक व्यासो वाजपति अयोनिजः त्रिसामा सामगः साम निर्वाणम भेषजम भीषक संन्यासकृत क्षमः शांतो निष्ठा शांति परायणम शुभांग शानिंद स्रष्ट्वा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत शिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमत्ताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः श्वंगः शतानंदो नंदी ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदीर्णः संवर्तः चतुर्निशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशः मानर चित्तः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः प्रद्युम्नो अमित विक्रमः कालनेमिनिः वीरः शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्यव विष्णुः वीर अंततो धनंजयः ब्रह्मणो ब्रह्मकृत ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर महाज्यवा महायज्ञो महाहवि स्त्रव्यः स्त्रीप्रियः श्रोतां स्तुति स्तोता रणप्रियः पूर्णपूर्इता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तिर तीर्थकरो वशुरेता वशुप्रदः वशुप्रदो वसुदेवो वशुर्वशुमना हवि संगतिः सकृतिः सत्तां सद्भूति सत्परायणः शूरसेना यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु नीलयो अनलयः दर्पः दर्पदो द्रप्तो दूरधरो अथा पराजितः विश्वमूर्ति महामूर्तिः दीप्तमूर्ति अमूर्तिमान अनेकमूर्ति रव्यक्तः सतमूर्ति शतानः एको नैकः सवहकः किं यत् तत् पद्मनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमांगो वरांगः चंदनागंधि वीरः विश्वमहाशून्यो घृता शिर अचल श्रचलः अमानी मादनो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो वृषो धृतिधरः सर्वशस्त्रभृतांबरः
प्रज्ञो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विदेकपात समावर्तो अनिवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोक सारंगः सुतंतु स्ततु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः शुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी सुवर्ण बिंदुर क्षोभ्यः शर्ववागी श्रवेश्वरः महाहृदो महागर्तो महाभूतो महानिधः कुमुदः कुंदरः कुंदः पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्च श्रुतापनः न्यग्रोधो औदुम्बरो अश्वत्थः चाणु रांद्र निषूदनः सहस्रार्ची सप्तजिव्यः सप्तदेहता सप्तवाहनः अमूर्तिर्नघो अचिन्त्यो भयकृत भयनाशः अणुः बृहद् कृशः स्थूलो गुण भ्रमिर्गुणो महान् अधृतः स्वधृतः स्वायस्य प्राङ्गवंशो वंशधरः भारकृत कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः दुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजिता सर्वशहो नियन्तां नियमो यमः सत्ववान् सात्विकः सत्यः सत्यधर्म परायणः अभिप्रायः प्रियार्हो अरः प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर हुत भुग विभु रविर विरोचनः सूर्यः सविता रविलोचनः अनंतो हुत भुग्भोक्ता सुखदो नैक जो अग्रजः अनिर्विणः सदामर्षि लोकधिष्ठान अद्भुतः शनात् सनातमः कपिलः कपिर्व्यः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अनोद्रः कुंडली चक्री विक्रम्य अर्जित शासनः शब्दातिकः सप्तसः शिशिरः सर्वरिकरः अक्रोः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वतमो विद्भयः पुण्यश्रवण कीर्तनः उत्तरणो दुष्कृतिहा पुण्यो दुः स्वप्नाप्रसन्नः वीरहा रक्षणः शंतो जीवनः पर्यवस्थितः अनंतरूपो अनंतश्री जितमन्यु भयापः चतुर्श्रो गंभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर् भुवो लक्ष्मीः सुव्यूरो रुचिरानगदः जननो जन जन्मादि भीमो भीम पराक्रमः आधार नीलयो धाता पुष्पहासः प्रजागरः उद्वगः सत्पथाचारः प्राणदः प्रणवः पडः प्रमाणं प्राण निलयः प्राणधृत प्राण जीवनः तत्वं तत्व विदेकात्मा जन्म मृत्यु जरातिगः भूर्भवः स्तवत् ऋत्वारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञ यज्ञभुक् यज्ञ साधनः यज्ञान्तकृत यज्ञगुहा मन्नमनादः एव च आत्मयोनि स्वयं जातो व्याख्यानः साम गायनः देवकीनन्दनः स्पष्टा शिक्षितः पापनाशनः शंख भ्रनन्दकी चक्री शांग गंधवा गदाधरः स्थांग पाणि रक्षोभ्यः शर्व प्रहर नायुधः शर्व प्रहर नायुध ओम नमः इति वनमाली गदी शांगी शंखी चक्री च नंदकी श्रीमान नारायणो विष्णु वासु देवो अभिरक्षतु। यदि यह वीडियो आपको अच्छा लगा हो तो प्लीज़ वीडियो को लाइक करें, वीडियो को ज़्यादा से ज़्यादा शेयर करें तथा चैनल पर पहली बार आए हैं तो चैनल को सब्सक्राइब करना ना भूलें। धन्यवाद।